माधवप्रियां लक्ष्मीं प्रियसखीं देवीं नमाम्यच्युतवल्लभां धनुर्धराय विद्महे सर्वसिद्धैः धीमहि तन्नो धरा प्रचोदयात् शृण्वन्ति श्रवणामृतस्य गोपां पुण्यामस्या उपसृणोभिवाचो महीं देवीं विश्वभक्तिमजूर्यां प्रत्येकेनेनादुम् अभिषायजानः रेधा विष्णुरुगायो विचक्रमे महीं दिवं पृथिवीमन्तरिक्षं तच्छ्रोणैति श्रवैच्छमाना पुण्यश्लोकं यजमानाय कृण्वति अतिथिर्देवा गन्धर्वा मनुष्याः पितरोऽसुरास्तेषां सर्वभूतानां माता मेधिनी महतामहि सावित्री गायत्री जगत्सर्वे पृथ्वी बहुला उक्त्वा भूता कथमाकाया सा सत्येत्यमृते दिवधिष्ठः मण्डपमध्ये चिन्तयेत् सकललोकधरित्रीं श्यामां विचित्रां नवरत्नभूषितां चतुर्भुजां तुङ्गपयोधरान्वितां इन्दीवराक्षीं नवशालिमञ्जरीं सुखं दधानां शरणं भजामहे तत्त्वमिवति तमुना पुनन्दो यत्र धीरामनसा वाचमक्कका अत्रास्तथा आयस्यानुजानने भद्रैनां लक्ष्मीर्निहिताभिवासी ओम भद्रं कर्णे विष्णुयामदेवाः भद्रं पश्येमाक्षभिरेत्राः श्रीरङ्गैः सुष्ठुभागं सस्तनूभिः विषेमदेवगितं यदायुः स्वस्ति न इन्द्रो रुद्रश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नक्षार्क्षो अरिष्टनेमिः स्वस्ति न बृहस्पति ददातु ओम शान्ति शान्ति शान्तिः ओम लं नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं दत्तासि तमेव केवलं हर्तासि तमेव सर्वं कल्पितं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ततं वस्मि सत्यं वस्मि अवधुमाम् अवक्तारम् अवश्रोतारम् अवधातारम् अवधातारो अवानुषामवशिष्यो अवपश्चात्तादो अवपुरस्तादो अवोत्तरात्तादो अवदक्षिणात्तादो अवसोर्ध्वात्तादो अवधरात्तादो सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं जन्ममयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं तच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमय विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वजायते सर्वं जगदिदं तत्त्वतिष्ठति सर्वं जगदिदं त्वयिलयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापोटलोनिलो नभः त्वं चत्वारि वा आत्मदाने त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारो स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मस्त्वं विष्णुस्त्वं रुद्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूतमसुवरं गणादीं पूर्वोच्चार्य वर्णादे निरन्तरम् अनुस्वारफलतरः వదదు పదిపడదు బందిపూడి గోయ ఇక్కడ దీనికి తోరాగే దానంలో పాల్గొనే భక్తులను సకాలంలో ఆలయ ప్రాంగణంలో చేరుకోవాల్సింది భక్తమాసల విజ్ఞప్తి. ఈరోజు శివరాత్రి సందర్భంగా పూజా కార్యక్రమం అనంతరం మధ్యాహ్నం స్వామివారి సన్నిధిలో మహా అన్నదాన కార్యక్రమం జరుగుతుంది. భక్తులందరూ కూడా అధిక సంఖ్యలో పాల్గొని